श्रीमच्छंकरभगवत्पादविरचितं श्रीमद्भगवद्गीताभाष्यम् अथ षष्ठोऽध्यायः। अतीतानन्तराध्यायान्ते ध्यानयोगस्य सम्यग्दर्शनं प्रति अन्तरङ्गस्य सूत्रभूताः श्लोकाः स्पर्शान् कृत्वा बहिः इत्यादयः उपदिष्टाः। तेषां वृत्तिस्थानीयः अयं षष्ठोऽध्यायः आरभ्यते। तत्र ध्यानयोगस्य बहिरङ्गं कर्म इति। यावत् ध्यानयोगारोहणसमर्थः तावत् गृहस्थेन अधिकृतेन कर्तव्यं कर्म इत्यतः तत् स्तौति अनाश्रित इति। ननु किमर्थं ध्यानयोगारोहण सीमाकरणं यावता अनुष्ठेयम् एव विहितं कर्म यावज्जीवम्। न आरुरुक्षोर्मुनैर्योगं कर्म कारणम् उच्यते इति विशेषणात् आरूढस्य च शमेन एव सम्बन्धकरणात्। आरुरुक्षोः आरूढस्य च शमः कर्म च उभयं कर्तव्यत्वेन अभिप्रेतं चेत् स्यात् तदा आरुरुक्षोः आरूढस्य च इति शमकर्म विषयभेदेन विशेषणं विभागकरणं च अनर्थकं स्यात्। तत्र आश्रमिणां कश्चित् योगम् आरुरुक्षुः भवति, आरूढश्च कश्चित्, अन्ये न आरुरुक्षवः न च आरूढाः। तानपेक्ष्य आरुरुक्षोः आरूढस्य च इति विशेषणं विभागकरणं च उपपद्यत एवेति चेत् न। तस्यैव इति वचनात् पुनः योगग्रहणाच्च योगारूढस्य इति। य आसीत् पूर्वं योगम् आरुरुक्षुः तस्य एव आरूढस्य शम एव कर्तव्यः कारणं योगफलं प्रति उच्यते इति। अतो न यावज्जीवं कर्तव्यत्वप्राप्तिः कस्यचित् अपि कर्मणः। योगविभ्रष्टवचनाच्च गृहस्थस्य चेत् कर्मिणो योगो विहितः षष्ठे अध्याये। सः योगविभ्रष्टो अपि कर्मगतिं कर्मफलं प्राप्नोति इति तस्य नाशाशङ्का अनुपपन्ना स्यात्। अवश्यं हि कृतं कर्म काम्यं नित्यं वा मोक्षस्य नित्यत्वात् अनारभ्यत्वे स्वं फलम् आरभत एव। नित्यस्य च कर्मणः वेदप्रमाणावत् बुद्धत्वात् फलेन भवितव्यम् इति अवोचाम, अन्यथा वेदस्य आनर्थक्यप्रसङ्गात् इति। न च कर्मणि सति उभयविभ्रष्टवचनम् अर्थवत् कर्मणो विभ्रंशकारणानुपत्तेः। कर्म कृतम् ईश्वरे सन्न्यस्य इति अतः कर्तुः कर्म फलं न आरभत इति चेत् न। ईश्वरे सन्न्यासस्य अधिकतर फलहेतुत्वोपपत्तेः। मोक्षाय एव इति चेत् स्वकर्मणां कृतानाम् ईश्वरे सन्न्यासो मोक्षाय एव न फलान्तराय योगसहितः योगाच्च विभ्रष्टः इत्यतः तं प्रति नाशाशङ्का उयुक्तैव इति चेत् न। एकाकी यतचित्तात्मा निराशीरपरिग्रहः ब्रह्मचारिव्रते स्थितः इति कर्मसन्न्यासविधानात्। न च अत्र ध्यानकाले स्त्रीसंहायत्वाशङ्का येन एकाकित्वं विधीयते। न च गृहस्थस्य निराशीरपरिग्रहः इत्यादि वचनम् अनुकूलम्। उभयविभ्रष्टप्रश्नानुपपत्तेश्च। अनाश्रित इत्यनेन कर्मिण एव सन्न्यासित्वं योगित्वं च उक्तम्। प्रतिषिद्धं च निरग्नेः अक्रियस्य च सन्न्यासित्वं योगित्वं चेति चेत् न। ध्यानयोगं प्रति बहिरङ्गस्य सतः कर्मणः फलाकाङ्क्षा सन्न्यासस्तुतिपरत्वात्।
न केवलं निरग्निः अक्रियः एव सन्न्यासी योगी च किन्तर्हि कर्म्यपि कर्मफलासंगं सन्न्यस्य कर्मयोगम् अनुष्ठिष्ठन् सत्त्वशुद्ध्यर्थं स सन्न्यासी च योगी च भवति इति स्तूयते। न च एकेन वाक्येन कर्मफलासंगसन्न्यासस्तुतिः चतुर्थाश्रमप्रतिषेधश्च उपपद्यते। न च प्रसिद्धं निरग्नेः अक्रियस्य परमार्थसन्न्यासिनः श्रुतिस्मृतिपुराणेतिहासयोगशास्त्रेषु विहितं सन्न्यासित्वं योगित्वं च प्रतिषेधति भगवान्। स्ववचनविरोधाच्च सर्वकर्माणि मनसा सन्न्यस्य नैव कुर्वन् न कारयन् आस्ते। मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिः विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः सर्वारम्भपरित्यागी इति च तत्र तत्र भगवता स्ववचनानि दर्शितानि। तैः विरुध्येत चतुर्थाश्रमप्रतिषेधः। तस्मात् मुनेः योगम् आरुरुक्षोः प्रतिपन्नगार्हस्थस्य अग्निहोत्रादिकर्म फलनिरपेक्षम् अनुष्ठीयमानं ध्यानयोगारोहण साधनत्वं सत्त्वशुद्धिद्वारेण प्रतिपद्यते इति स सन्न्यासी च योगी च इति स्तूयते। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। अनाश्रितः न आश्रितः अनाश्रितः किं कर्मफलं कर्मणां फलं कर्मफलं यत् तद् अनाश्रितः कर्मफल तृष्णारहित इत्यर्थः। यो हि कर्मफले तृष्णावान् सः कर्मफलम् आश्रितः भवति। अयन्तु तद्विपरीतः अतः अनाश्रितः कर्मफलम्। एवं भूतः सन् कार्यं कर्तव्यं नित्यं काम्यविपरीतम् अग्निहोत्रादिकं कर्म करोति निर्वर्तयति यः कश्चित् ईदृशः कर्मी स कर्म्यन्तरेभ्यो विशिष्यते इत्येवम् अर्थम् आह। स सन्न्यासी च योगी च इति। सन्न्यासः परित्यागः स यस्यास्ति स सन्न्यासी च योगी च योगः चित्तसमाधानं स यस्य अस्ति स योगी च इति एवं गुणसम्पन्नः अयं मन्तव्यः। न केवलं निरग्निः अक्रिय एव सन्न्यासी योगी च इति मन्तव्यः। निर्गताः अग्नयः कर्माङ्गभूताः यस्मात् स निरग्निः। अक्रियश्च अनग्निसाधना अपि अविद्यमानाः क्रियाः तपोदानादिकाः यस्य असौ अक्रियः। ननु च निरग्नेः अक्रियस्य एव श्रुतिस्मृतियोगशास्त्रेषु सन्न्यासित्वं योगित्वं च प्रसिद्धम्। कथम् इह साग्नेः सक्रियस्य च सन्न्यासित्वं योगित्वं च अप्रसिद्धम् उच्यते इति। न एष दोषः कयाचित् गुणवृत्त्या उभयस्य सम्पिपादयिषित्वात्। तत्कथं कर्मफलसङ्कल्पसन्न्यासात् सन्न्यासित्वं योगाङ्गत्वेन च कर्मानुष्ठानात् कर्मफलसङ्कल्पस्य च चित्तविक्षेपहेतोः परित्यागात् योगित्वं च इति गौणम् उभयम्। न पुनः मुख्यं सन्न्यासित्वं योगित्वं च अभिप्रेतम् इति एतम् अर्थं दर्शयितुम् आह। यं सन्न्यासम् इति प्राहुः योगं तं विद्धि पाण्डव। न यः सन्न्यस्तसङ्कल्पो योगी भवति कश्चन। यं सर्वकर्म तत्फलपरित्यागलक्षणं परमार्थसन्न्यासं सन्न्यासम् इति प्राहुः श्रुतिस्मृतिविदः। योगं कर्मानुष्ठानलक्षणं तं परमार्थसन्न्यासं विद्धि जानीहि हे पाण्डव। कर्मयोगस्य प्रवृत्तिलक्षणस्य तद्विपरीतेन निवृत्तिलक्षणेन
कर्मयोगस्य प्रवृत्तिलक्षणस्य तद्विपरीतेन निवृत्तिलक्षणेन परमार्थसन्न्यासेन कीदृशं सामान्यम् अंगीकृत्य तद्भाव उच्यते इति अपेक्षायाम् इदम् उच्यते। अस्ति हि परमार्थसन्न्यासेन सादृश्यं कर्तृद्वारकं कर्मयोगस्य। यो हि परमार्थसन्न्यासी च स त्यक्त सर्वकर्मसाधनतया सर्वकर्म तत्फलविषयं संकल्पं प्रवृत्ति हेतुकाम् अकारणं सन्न्यस्यति। अयमपि कर्मयोगी कर्म कुर्वाण एव फलविषयं संकल्पं सन्न्यस्यति इत्येतम् अर्थं दर्शयिष्यन् आह। न हि यस्मात् असन्न्यस्तसंकल्पः असन्न्यस्तः अपरित्यक्तः फलविषयः संकल्पः अभिसन्धिः येन सः असन्न्यस्तसंकल्पः कश्चन कश्चिदपि कर्मी योगी समाधानवान् भवति न संभवति इत्यर्थः। फलसंकल्पस्य चित्तविक्षेप हेतुत्वात्। तस्मात् यः कश्चन कर्मी सन्न्यस्तफलसंकल्पो भवेत् स योगी समाधानवान् अविक्षिप्तचित्तो भवेत्। चित्तविक्षेप हेतोः फलसंकल्पस्य सन्न्यस्तत्वादि इति अभिप्रायः। एवं परमार्थसन्न्यास कर्मयोगयोः कर्तृद्वारकं सन्न्यास सामान्यम् अपेक्ष्य यं सन्न्यासम् इति प्राहुः योगं तं विद्धि पाण्डव इति कर्मयोगस्य स्तुत्यर्थं सन्न्यासत्वम् उक्तम्। ध्यानयोगस्य फलनिरपेक्षः कर्मयोगो बहिरंगं साधनम् इति तं सन्न्यासत्वेन स्तुत्वा अधुना कर्मयोगस्य ध्यानयोगसाधनत्वं दर्शयति। आरुरुक्षोर्मुनेर्योगं कर्मकारणम् उच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। आरुरुक्षोः आरूढम् इच्छतः अनारूढस्य ध्यानयोगे अवस्थातुम् अशक्तस्य एव इत्यर्थः। कस्य तस्य आरुरुक्षोः? मुनेः कर्मफलसन्न्यासिनः इत्यर्थः। किम् आरुरुक्षोः? योगम् कर्म कारणं साधनम् उच्यते। योगारूढस्य पुनः तस्यैव शमः उपशमः सर्वकर्मभ्यो निवृत्तिः कारणं योगारूढस्य साधनम् उच्यते इति अर्थः। यावद्यावत् कर्मभ्यः उपरमते तावत् निरायासस्य जितेन्द्रियस्य चित्तं समाधीयते। तथा सति स झटिति योगारूढो भवति। तथा च उक्तं व्यासेन न एतादृशं ब्राह्मणस्य अस्ति वित्तं यथा एकता समता सत्यता च शीलं स्थितिर्दण्डनिधानम् आर्जवं ततश्चोपरमः क्रियाभ्यः इति। अथ इदानीं कदा योगारूढो भवति इत्युच्यते। यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते। यदा समाधीयमानचित्तो योगी हि इन्द्रियार्थेषु इन्द्रियाणाम् अर्थाः शब्दादयः तेषु इन्द्रियार्थेषु कर्मसु च नित्य नैमित्तिक काम्य प्रतिषिद्धेषु प्रयोजनाभावबुद्ध्या न अनुषज्यते अनुषंगं कर्तव्यता बुद्धिं न करोति इत्यर्थः। सर्वसंकल्पसन्न्यासी सर्वान् संकल्पान् इह अमुत्र अर्थ कामहेतून् सन्न्यसितुं शीलम् अस्य इति सर्वसंकल्पसन्न्यासी। योगारूढः प्राप्तयोग इत्येतत्। तदा तस्मिन् काले उच्यते। सर्वसंकल्पसन्न्यासी इति वचनात् सर्वांश्च कामान् सर्वाणि च कर्माणि सन्न्यस्येत्यर्थः। संकल्पमूला हि सर्वे कामाः। संकल्पमूलः कामो वै यज्ञाः संकल्पसंभवाः।
काम जानामि ते मूलं संकल्पात् किल जायसे न त्वां संकल्पयिष्यामि तेन मे न भविष्यसि इत्यादि स्मृतेः। सर्वकर्म परित्यागे च सर्वकर्म संन्यासः सिद्धो भवति। स यथा कामो भवति तत् क्रतुर्भवति, यत् क्रतुर्भवति तत् कर्म कुरुते इत्यादि श्रुतिभ्यः। यद् यद्धि कुरुते जन्तुः तत्तत् कामस्य चेष्टितम् इत्यादि स्मृतिभ्यश्च। न्यायाच्च न हि सर्वसंकल्पसन्न्यासे कश्चित् स्पन्दितुम् अपि शक्तः। तस्मात् सर्वसंकल्पसन्न्यासी इति वचनात् सर्वान् कामान् सर्वाणि कर्माणि च त्याजयति भगवान्। यदा एवं योगारूढः तदा तेन आत्मा उद्धृतो भवति संसाराद् अनर्थजातात्। अतः उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। उद्धरेत् संसार सागरे निमग्नम् आत्मना आत्मानं ततः उत ऊर्ध्वं हरेत् उद्धरेत्। रूढताम् आपादयेत् इति अर्थः। न आत्मानम् अवसादयेत्, न अधया नयेत्, न अधया गमयेत्। आत्मैव हि यस्मात् आत्मनः बन्धुः, न हि अन्यः कश्चित् बन्धुः यः संसारमुक्तये भवति। बन्धुः अपि तावत् मोक्षं प्रति प्रतिकूल एव, स्नेहादि बन्धनायतनत्वात्। तस्मात् युक्तम् अवधारणम् आत्मैव ह्यात्मनो बन्धुः इति। आत्मैव रिपुः शत्रुः। यः अन्यः अपकारी बाह्यः शत्रुः सः अपि आत्मप्रयुक्त एव इति युक्तम् एव अवधारणम् आत्मैव रिपुरात्मनः इति। आत्मैव बन्धुः आत्मैव रिपुः आत्मनः इति उक्तम्। तत्र किं लक्षण आत्मा आत्मनो बन्धुः, किं लक्षणो वा आत्मा आत्मनो रिपुः इत्युच्यते। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। बन्धुः आत्मा आत्मनः तस्य, तस्य आत्मनः स आत्मा बन्धुः, येन आत्मना आत्मैव जितः। आत्मा कार्यकरणसंघातो येन वशीकृतः, जितेन्द्रिय इति अर्थः। अनात्मनस्तु अजितात्मनस्तु शत्रुत्वे शत्रुभावे वर्तेत आत्मैव शत्रुवत्। यथा अनात्मा शत्रुः आत्मनः अपकारी तथा आत्मा आत्मन अपकारे वर्तेत इति अर्थः। जितात्मनः प्रशान्तस्य परम् आत्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयोः। जितात्मनः कार्यकरणसंघात आत्मा जितो येन सः जितात्मा तस्य जितात्मनः प्रशान्तस्य प्रसन्न अंतःकरणस्य सतः सन्यासिनः परमात्मा समाहितः साक्षात् आत्मभावेन वर्तते इत्यर्थः। किंच शीतोष्ण सुखदुःखेषु तथा माने अपमाने च मानापमानयोः पूजा परिभवयोः समः स्यात्। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः। ज्ञान विज्ञान तृप्तात्मा। ज्ञानं शास्त्रोक्तपदार्थानां परिज्ञानं, विज्ञानं तु शास्त्रतो ज्ञातानां तथैव स्वानुभवकरणं। ताभ्यां ज्ञानविज्ञानाभ्यां तृप्तः संजातालं प्रत्ययः। आत्मा अंतःकरणं यस्य सः ज्ञानविज्ञानतृप्तात्मा कूटस्थः अप्रकम्प्यः भवति इत्यर्थः। विजितेन्द्रियश्च। य ईदृशः
युक्तः समाहितः इति स उच्यते कथ्यते। स योगी समलोष्टाश्मकाञ्चनः। लोष्टाश्मकाञ्चनानि समानि यस्य सः समलोष्टाश्मकाञ्चनः। किंच सुहृन्मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। सुहृत् इत्यादि श्लोकार्धम् एकं पदम्। सुहृत् इति प्रत्युपकारम् अनपेक्ष्य उपकर्ता। मित्रं स्नेहवान्, अरिः शत्रुः, उदासीनः न कस्यचित् पक्षं भजते, मध्यस्थः यो विरुद्धयोः उभयोः हितैषी, द्वेष्यः आत्मनः अप्रियः, बन्धुः सम्बन्धी इति एतेषु साधुषु शास्त्रानुवर्तिषु अपि च पापेषु प्रतिषिद्धकादिषु सर्वेषु एतेषु समबुद्धिः। कः किं कर्म इति अव्यापृत बुद्धिः इति अर्थः। विशिष्यते विमुच्यते इति वा पाठान्तरम्। योगारूढानां सर्वेषाम् अयम् उत्तम इत्यर्थः। अत एवम् उक्तम् उत्तमफलप्राप्तये। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः, एकाकी यतचित्तात्मा निराशीरपरिग्रहः। योगी ध्यायी युञ्जीत समादध्यात् सततं सर्वदा आत्मानं अंतःकरणं रहसि एकान्ते गिरिगुहादौ स्थितः सन् एकाकी असहायः। रहसि स्थितः एकाकी च इति विशेषणात् संन्यासं कृत्वा इत्यर्थः। यतचित्तात्मा चित्तम् अंतःकरणम् आत्मा देहश्च संयतौ यस्य सः यतचित्तात्मा। निराशीः वीततृष्णः अपरिग्रहः परिग्रहरहितश्चेत्यर्थः। संन्यासित्वेपि त्यक्तसर्वपरिग्रहः सन् युञ्जीत इत्यर्थः। अथ इदानीं योगं युञ्जतः आसनाहारविहारादीनां योगसाधनत्वेन नियमो वक्तव्यः। प्राप्तयोगस्य लक्षणं तत्फलादि च इति अत आरभ्यते। तत्र आसनम् एव तावत् प्रथमम् उच्यते। शुचौ देशे प्रतिष्ठाप्य स्थिरम् आसनमात्मनः, नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरम्। शुचौ शुद्धे विविक्ते स्वभावतः संस्कारतो वा देशे स्थाने प्रतिष्ठाप्य स्थिरम् अचलम् आत्मनः आसनं न अति उच्छ्रितं न अतीव उच्छ्रितं न अपि अतिनीचं तच्च चैलाजनकुशोत्तरं चैलम् अजनं कुशाश्च उत्तरे यस्मिन् आसने तत् आसनं चैलाजनकुशोत्तरम्। पाठक्रमाद्विपरीतः अत्र क्रमः चैलादीनाम्। प्रतिष्ठाप्य किम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जाद् योगम् आत्मविशुद्धये। तत्र तस्मिन् आसने उपविश्य योगं युञ्जयात्। कथं सर्वविषयेभ्यः उपसंवृत्य एकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः चित्तं च इन्द्रियाणि च चित्तेन्द्रियाणि तेषां क्रियाः संयता यस्य सः यतचित्तेन्द्रियक्रियः। स किमर्थं योगं युञ्ज्यात् इत्याह आत्मविशुद्धये अंतःकरणस्य विशुद्ध्यर्थम् इति एतत्। बाह्यम् आसनम् उक्तम्। अधुना शरीरधारणं कथम् इति उच्यते। समं कायशिरोग्रीवं धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। समं कायशिरोग्रीवं कायश्च शिरश्च ग्रीवा च कायशिरोग्रीवं तत् समं धारयन् अचलं च। समं धारयतः चलनं संभवति, अतः विषनष्टि अचलम् इति।
स्थिरः स्थिरो भूत्वा इत्यर्थः। स्वं नासिकाग्रं सम्प्रेक्ष्य सम्यक् प्रेक्षणं दर्शनं कृत्वा इव इति। इव शब्दो लुप्तो द्रष्टव्यः। न हि स्वनासिकाग्र सम्प्रेक्षणम् इह विदित्सितम्। किन्तर्हि चक्षुषो दृष्टिसन्निपातः स च अंतःकरण समाधानापेक्षो विवक्षितः। स्वनासिकाग्र सम्प्रेक्षणम् एव चेत् विवक्षितम् मनः तत्रैव समाधीयेत नात्मनि। आत्मनि हि मनसः समाधानं वक्ष्यति आत्मसंस्थं मनः कृत्वा इति। तस्मात् इव शब्दलोपेन अक्ष्णोः दृष्टिसन्निपात एव सम्प्रेक्ष्य इति उच्यते। दिशश्च अनवलोकयन् दिशाञ्च अवलोकनम् अन्तराकुर्वन् इति एतत्। किञ्च प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत मत्परः। प्रशान्तात्मा प्रकर्षेण शान्तः आत्मा अंतःकरणं यस्य सोऽयं प्रशान्तात्मा। विगतभिः विगतभयः ब्रह्मचारिव्रते स्थितः ब्रह्मचारिणो व्रतं ब्रह्मचर्यं गुरुशुश्रूषाभिक्षान्न भुक्त्यादि तस्मिन् स्थितः तद् अनुष्ठाता भवेत् इति अर्थः। किञ्च मनः संयम्य मनसः वृत्तिः उपसंवृत्य इत्येतत् मच्चित्तः। मयि परमेश्वरे चित्तं यस्य सोऽयं मच्चित्तः। युक्तः समाहितः सन् आसीत उपविशेत्। मत्परः अहं परो यस्य सोऽयं मत्परो भवति। कश्चित् रागी स्त्रीचित्तः न तु स्त्रियमेव परत्वेन गृह्णाति। किन्तर्हि राजानं महादेवं वा। अयं तु मच्चित्तो मत्परश्च। अथेदानीं योगफलम् उच्यते। युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थाम् अधिगच्छति। युञ्जन् समाधानं कुर्वन् एवं यथोक्तेन विधानेन सदा आत्मानं सर्वदा योगी नियतमानसः नियतं संयतं मानसं मनो यस्य सोऽयं नियतमानसः। शान्तिम् उपरतिं निर्वाणपरमां निर्वाणं मोक्षः तत्परमानिष्ठा यस्याः शान्तेः सा निर्वाणपरमा तां निर्वाणपरमां मत्संस्थां मदधीनाम् अधिगच्छति प्राप्नोति। इदानीं योगिनः आहारादि नियम उच्यते। नात्यश्नतस्तु योगोऽस्ति न चैकान्तं मनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन। न अति अश्नतः आत्मसंमितम् अन्न परिमाणम् अतीत्य अश्नतः अत्यश्नतः न योगः अस्ति। न च एकान्तम् अनश्नतः योगः अस्ति। यदुह वा आत्मसंमितम् अन्नं तदवति तन्न हिनस्ति यद्भूयो हिनस्ति तद्यत् कनीयोन्नं न तद्वत् तदवति इति श्रुतेः। तस्मात् योगी न आत्मसंमितात् अन्नात् अधिकं न्यूनं वा अश्नीयात्। अथवा योगिनः योगशास्त्रे परिपठितात् अन्नपरिमाणात् अतिमात्रम् अश्नतः योगो नास्ति। उक्तं हि अर्धं सव्यञ्जनान्नस्य तृतीयम् उदकस्य च वायोः सञ्चरणार्थं तु चतुर्थम् अवशेषयेत् इत्यादि परिमाणम्। तथा न च अतिस्वप्नशीलस्य योगो भवति नैव च अतिमात्रं जाग्रतो भवति च अर्जुन। कथं पुनः योगो भवति इति उच्यते। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः।
युक्ताहार विहारस्य आर्यते इति आहारः अन्नम्। विहरणं विहारः पादक्रमः। तौ युक्तौ नियतपरिमाणौ यस्य सः युक्ताहार विहारः तस्य। तथा युक्तचेष्टस्य युक्ता नियता चेष्टा यस्य कर्मसु तस्य। तथा युक्तस्वप्नावबोधस्य युक्तौ स्वप्नश्च अवबोधश्च तौ नियतकालौ यस्य तस्य। युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगिनो योगो भवति। दुःखः दुःखानि सर्वाणि हन्ति इति दुःखः। सर्वसंसार दुःखक्षयकृत योगः भवति इति अर्थः। अथ अधुना कदा युक्तो भवति इत्युच्यते। यदा विनयतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा। यदा विनियतं विशेषेण नियतं संयतम् एकाग्रताम् आपन्नं चित्तं हित्वा बाह्यार्थचिन्ताम् आत्मनि एव केवले अवतिष्ठते स्वात्मनि स्थितिं लभते इत्यर्थः। निःस्पृहः सर्वकामेभ्यः निर्गता दृष्टा दृष्टविषयेभ्यः स्पृहा तृष्णा यस्य योगिनः सः युक्तः समाहितः इति उच्यते तदा तस्मिन् काले। तस्य योगिनः समाहितं यत् चित्तं तस्य उपमा उच्यते। यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। यथा दीपः प्रदीपः निवातस्थः निवाते वातवर्जिते देशे स्थितः न इंगते न चलति सा उपमा उपमीयते अनया इत्युपमा योगज्ञैः चित्तप्रचारदर्शिभिः स्मृता चिन्तिता योगिनो यतचित्तस्य संयत अंतःकरणस्य युञ्जतो योगम् अनुतिष्ठतः आत्मनः समाधिम् अनुतिष्ठत इत्यर्थः। एवं योगाभ्यास बलात् एकाग्रीभूतं निवात प्रदीपकल्पं सत् यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। यत्र यस्मिन् काले उपरमते चित्तं उपरतिं गच्छति निरुद्धं सर्वतो निवारित प्रचारं योगसेवया योग अनुष्ठानेन यत्र च एव यस्मिंश्च काले आत्मना समाधिपरिशुद्धेन अंतःकरणेन आत्मानं परं चैतन्यं ज्योतिस्वरूपं पश्यन् उपलभमानः स्वे एव आत्मने तुष्यति तुष्टिं भजते। किंच सुखम् आत्यन्तिकं यत्तद् बुद्धिग्राह्यम् अतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः। सुखम् आत्यन्तिकम् अत्यन्तम् एव भवति इति आत्यन्तिकम् अनन्तम् इति अर्थः। यत् तद् बुद्धिग्राह्यं बुद्ध्या एव इन्द्रियनिरपेक्षया गृह्यते इति बुद्धिग्राह्यम्। अतीन्द्रियम् इन्द्रियगोचरातीतम् अविषयजनितम् इति अर्थः। वेत्ति तत् ईदृशं सुखम् अनुभवति यत्र यस्मिन् काले न च एव अयं विद्वान् आत्मस्वरूपे स्थितः तस्मात् नैव चलति तत्त्वतः तत्त्वस्वरूपात् न प्रच्यवते इति अर्थः। किंच यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते। यं लब्ध्वा यम् आत्मलाभं लब्ध्वा प्राप्य च अपरम् अन्यत् लाभं लाभान्तरं ततः अधिकम् अस्ति इति न मन्यते न चिन्तयति। किंच यस्मिन् आत्मतत्त्वे स्थितः दुःखेन शस्त्रनिपातादिलक्षणेन गुरुणा महता अपि न विचाल्यते।
यत्रोपरमते इति अद्य आरभ्य यावद्भिः विशेषणैः विशिष्ट आत्मावस्था विशेषः योग उक्तः तं विद्यात् दुःख संयोग वियोगं योग संनितं स निश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा तं विद्यात् विजानीयात् दुःख संयोग वियोगं दुःखैः संयोगः दुःख संयोगः तेन वियोगः दुःख संयोग वियोगः तं दुःख संयोग वियोगं योग इति एव संनितं विपरीत लक्षणेन विद्यात् विजानीयात् इत्यर्थः योगफलम् उपसंवृत्य पुनरन्वारम्भेण योगस्य कर्तव्यता उच्यते निश्चया निर्वेदयोः योगसाधनत्व विधानार्थम् स यथोक्तफलो योगः निश्चयेन अध्यवसायेन योक्तव्यः अनिर्विण्णचेतसा न निर्विण्णम् अनिर्विण्णम् किन्तत् चेतः तेन निर्वेदरहितेन चेतसा चित्तेन इति अर्थः किंच संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् अशेषतः मनसैवेन्द्रियग्रामम् विनियम्य समन्ततः संकल्पप्रभवान् संकल्पः प्रभवा येषां कामानां ते संकल्पप्रभवाः कामाः तान् त्यक्त्वा परित्यज्य सर्वान् अशेषतः निर्लेपेन किंच मनसा एव विवेकयुक्तेन इन्द्रियग्रामम् इन्द्रियसमुदायं विनियम्य नियमनं कृत्वा समन्ततः समन्तात् शनैः शनैरुपरमेद् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् शनैः शनैः न सहसा उपरमेत् उपरतिं कुर्यात् कया बुद्ध्या किं विशिष्टया धृतिगृहीतया धृत्या धैर्येण गृहीतया धृतिगृहीतया धैर्येण युक्तया इत्यर्थः आत्मसंस्थम् आत्मनि संस्थितम् आत्मैव सर्वं न ततः अन्यत् किञ्चिदस्ति इति एवम् आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् एष योगस्य परमो विधिः तत्र एवम् आत्मसंस्थं मनः कर्तुं प्रवृत्तः योगी यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्य तद् आत्मन्येव वशं नयेत् यतः यतः यस्माद् यस्माद् निमित्तात् शब्दादेः निश्चरति निर्गच्छति स्वभावदोषात् मनः चञ्चलम् अत्यर्थं चलम् अत एव अस्थिरं ततस्ततः तस्मात् तस्मात् शब्दादेः निमित्तात् नियम्य तत्तन्निमित्तं याथात्म्य निरूपणेन आभासीकृत्य वैराग्यभावनया च एतत् मनः आत्मनि एव वशं नयेत् आत्मवश्यताम् आपादयेत् एवं योगाभ्यासबलात् योगिनः आत्मनि एव प्रशाम्यति मनः प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषम् प्रशान्तमनसं प्रकर्षेण शान्तं मनः यस्य सः प्रशान्तमनः तं प्रशान्तमनसं हि एनं योगिनं सुखम् उत्तमं निरतिशयम् उपैति उपगच्छति शान्तरजसं प्रक्षीणमोहादिक्लेश रजसमित्यर्थः ब्रह्मभूतं जीवन्मुक्तं ब्रह्मैव सर्वम् इति एवं निश्चयवन्तं ब्रह्मभूतम् अकल्मषं धर्म अधर्मादिवर्जितम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते युञ्जन् एवं यथोक्तेन क्रमेण योगी योगान्तराय वर्जितः
सदा सर्वदा आत्मनं विगतकल्मषः विगतपापः सुखेन अनायासेन ब्रह्म संस्पर्शं ब्रह्मणा परेण संस्पर्शो यस्य तत् ब्रह्म संस्पर्शम् सुखम् अत्यन्तम् अन्तम् अतीत्य वर्तत इति अत्यन्तम् अन्तम् उत्कृष्टं निरतिशयम् अश्नुते व्याप्नोति। इदानीं योगस्य यत् फलं ब्रह्मैकत्वदर्शनं सर्वसंसारविच्छेदकारणं तत् प्रदर्श्यते। सर्वभूतस्थमात्मानं सर्वभूतानि चात्मने ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। सर्वभूतस्थं सर्वेषु भूतेषु स्थितं स्वम् आत्मानं सर्वभूतानि च आत्मनि ब्रह्मादीनि स्तंभपर्यन्तानि च सर्वभूतानि आत्मनि एकतां गतानि ईक्षते पश्यति। योगयुक्तात्मा समाहित अंतःकरणः सर्वत्र समदर्शनः सर्वेषु ब्रह्मादिस्थावरान्तेषु विषमेषु सर्वभूतेषु समं निर्विशेषं ब्रह्मात्मैकत्वविषयं दर्शनं ज्ञानं यस्य स सर्वत्रः समदर्शनः। एतस्य आत्मैकत्वदर्शनस्य फलम् उच्यते। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। यो मां पश्यति वासुदेवं सर्वस्य आत्मानं सर्वत्र सर्वेषु भूतेषु सर्वं च ब्रह्मादिभूतजातं मयि सर्वात्मनि पश्यति तस्य एवम् आत्मैकत्वदर्शिनः अहम् ईश्वरो न प्रणश्यामि न परोक्षतां गमिष्यामि स च मे न प्रणश्यति स च विद्वान् मम वासुदेवस्य न प्रणश्यति न परोक्षो भवति तस्य च मम च एकात्मकत्वात् स्वात्मा हि नाम आत्मनः प्रिय एव भवति यस्माच्च अहम् एव सर्वात्मैकत्वदर्शी। इत्येतत् पूर्वश्लोकार्थं सम्यक् दर्शनम् अनूद्य तत्फलं मोक्षः अभिधीयते। सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। सर्वथा सर्वप्रकारैः वर्तमानः अपि सम्यग्दर्शी योगी मयि वैष्णवे परमे पदे वर्तते नित्यमुक्त एव सः न मोक्षं प्रति केनचित् प्रतिबध्यते इत्यर्थः। किंच अन्यत् आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। आत्मौपम्येन आत्मा स्वयं एव उपमीयते अनया इति उपमा तस्या उपमाया भावः औपम्यं तेन आत्मौपम्येन। सर्वत्र सर्वभूतेषु समं तुल्यं पश्यति यः अर्जुन स च किं समं पश्यति इत्युच्यते। यथा मम सुखम् इष्टं तथा सर्वप्राणिनां सुखम् अनुकूलम् वा शब्दः च अर्थे। यदि वा यच्च दुःखं मम प्रतिकूलम् अनिष्टं यथा तथा सर्वप्राणिनां दुःखम् अनिष्टं प्रतिकूलम् इत्येवम् आत्मौपम्येन सुखदुःखे अनुकूल प्रतिकूले तुल्यतया सर्वभूतेषु समं पश्यति न कस्यचित् प्रतिकूलमाचरति अहिंसक इत्यर्थः। यः एवम् अहिंसकः सम्यक् दर्शननिष्ठः स योगी परमः उत्कृष्टः मतः अभिप्रेतः सर्वयोगिनां मध्ये। एतस्य यथोक्तस्य सम्यक् दर्शनलक्षणस्य योगस्य दुःख सम्पाद्यताम् आलक्ष्य शुश्रूषुः ध्रुवं तत्प्राप्तुपायम् अर्जुन उवाच। योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि
चञ्चलत्वात् स्थितिं स्थिराम्। यः अयं योगः त्वया प्रोक्तः साम्येन समत्वेन हे मधुसूदन, एतस्य योगस्य अहं न पश्यामि न उपलभे चञ्चलत्वात् मनसः। किं स्थिराम् अचलां स्थितिम्। प्रसिद्धम् एतत् चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढम्, तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। चञ्चलं हि मनः कृष्ण इति कृषतेः विलेखनार्थस्य रूपम्। भक्तजन पापादिदोषाकर्षणात् कृष्णः तस्य सम्बुद्धिः हे कृष्ण। हि यस्मात् मनः चञ्चलं न केवलम् अत्यर्थं चञ्चलं प्रमाथि च प्रमथनशीलं प्रमथनाति शरीरम् इन्द्रियाणि च विक्षिपत् सत् परवशीकरोति। किञ्च बलवत् प्रबलं न केनचित् नियन्तुं शक्यं दुर्निवारत्वात्। किञ्च दृढं तन्तुनागवत् अच्छेद्यम्। तस्य एवं भूतस्य मनसः अहं निरोधं मन्ये वायोरिव। यथा वायोः दुष्करो निग्रहः ततः अपि दुष्करं मन्ये इति अभिप्रायः। श्रीभगवानुवाच एवमेतत् यथा ब्रवीषि। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम्, अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। असंशयं न अस्ति संशयः मनो दुर्निग्रहं चलम् इति अत्र हे महाबाहो। किन्तु अभ्यासेन तु अभ्यासो नाम चित्तभूमौ कस्याञ्चित् समानप्रत्ययावृत्तिः चित्तस्य। वैराग्येण वैराग्यं नाम दृष्ट अदृष्टेष् इष्ट उभोगेषु दोषदर्शन अभ्यासात् वैतृष्ण्यम्। तेन च वैराग्येण गृह्यते विक्षेपरूपः प्रचारः चित्तस्य। एवं तत् मनः गृह्यते निगृह्यते निरुध्यते इति अर्थः। यः पुनः असंयतात्मा तेन असंयतात्मना योगो दुष्प्राप इति मे मतिः। वश्यात्मना तु यतता शक्यो वाप्तुम् उपायतः। असंयतात्मना अभ्यास वैराग्याभ्याम् असंयतः आत्मा अंतःकरणं यस्य सोऽयम् असंयतात्मा। तेन असंयतात्मना योगो दुष्प्रापः दुःखेन प्राप्यत इति मे मतिः। यस्तु पुनः वश्यात्मा अभ्यास वैराग्याभ्याम् वश्यत्वम् आपादितः आत्मा मनः यस्य सोऽयं वश्यात्मा। तेन वश्यात्मना तु यतता भूयः अपि प्रयत्नं कुर्वता शक्यः अवाप्तुं योगः उपायतः यथोक्तादुपायात्। तत्र योगाभ्यास अंगीकरणेन इहलोक परलोक प्राप्ति निमित्तानि कर्माणि संन्यस्तानि। योगसिद्धिफलं च मोक्षसाधनं सम्यक् दर्शनं न प्राप्तम् इति। योगी योगमार्गात् मरणकाले चलितचित्तः इति तस्य नाशम् आशंक्य अर्जुन उवाच अयतिः श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योग संसिद्धिं कांगतिं कृष्ण गच्छति। अयतिः अप्रयत्नवान् योग मार्गे श्रद्धया आस्तिक बुद्ध्या च उपेतः योगात् अंतकाले च चलितं मानसं मनो यस्य सः चलितमानसः भ्रष्टस्मृतिः सः अप्राप्य योग संसिद्धिं योगफलं सम्यक् दर्शनं कांगतिं हे कृष्ण गच्छति। कच्चिन्नो भय विभ्रष्टश्चिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहु विमूढो ब्रह्मणः पथि। कच्चित् किं न उभय विभ्रष्टः कर्ममार्गात् योगमार्गाच्च विभ्रष्टः सन् छिन्नाभ्रम इव नश्यति।
किं वा न नश्यति अप्रतिष्ठो निराश्रयः हे महाबाहो विमूढः सन् ब्रह्मणः पथि ब्रह्म प्राप्ति मार्गे। एतन्मे संशयं कृष्ण छेत्तुम् अर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता न युपपद्यते। एतत् मे मम संशयं कृष्ण छेत्तुम् अपनेतुम् अर्हसि अशेषतः। त्वत्तः अन्यः ऋषिः देवो वा छेत्ता नाशयिता संशयस्य अस्य न हि यस्मात् उपपद्यते न संभवति अतः त्वमेव छेत्तुम् अर्हसि इत्यर्थः। श्री भगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। हे पार्थ नैव इह लोके न अमुत्र परस्मिन् वा लोके विनाशः तस्य विद्यते न अस्ति। नाशो नाम पूर्वस्मात् हीनजन्म प्राप्तिः स योगभ्रष्टस्य न अस्ति। न हि यस्मात् कल्याणकृत् शुभकृत् कश्चित् दुर्गतिं कुत्सितां गतिं हेतात तनोति आत्मानं पुत्ररूपेण इति पिता तात उच्यते। पिता एव पुत्र इति पुत्रः अपि तात उच्यते। शिष्यः अपि पुत्र उच्यते यतो न गच्छति किन्तु अस्य भवति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वतीः समाः शुचीनां श्रीमतां गेहे योगो भ्रष्टो विजायते। योगमार्गे प्रवृत्तः सन्यासी सामर्थ्यात् प्राप्य गत्वा पुण्यकृताम् अश्वमेधादियाजनां लोकान् तत्र च उषित्वा वासम् अनुभूय शाश्वतीः नित्याः समाः संवत्सरान् तद्भोगक्षये शुचीनां यथोक्तकारिणां श्रीमतां विभूतिमतां गेहे गृहे योगभ्रष्टः अभिजायते। अथवा योगिनाम् एव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्। अथवा श्रीमतां कुलात् अन्यस्मिन् योगिनाम् एव दरिद्राणां कुले भवति जायते धीमतां बुद्धिमताम्। एतत् हि जन्म यत् दरिद्राणां योगिनां कुले दुर्लभं दुःख लभ्यतरं पूर्वम् अपेक्ष्य लोके जन्म यत् ईदृशं यथोक्त विशेषणे कुले। यस्मात् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन। तत्र योगिनां कुले तं बुद्धिसंयोगं लभते पौर्वदेहिकं पूर्वस्मिन् देहे भवं पौर्वदेहिकं यतते च प्रयत्नं च करोति ततः तस्मात् पूर्वकृतात् संस्कारात् भूयः बहुतरं संसिद्धौ संसिद्धिनिमित्तं हे कुरुनन्दन। कथं पूर्वदेह बुद्धिसंयोग इति तदुच्यते। पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते। यः पूर्वजन्मनि कृतः अभ्यासः सः पूर्वाभ्यासः तेनैव बलवता ह्रियते संसिद्धौ हि यस्मात् अवशः अपि सः योगभ्रष्टः। न कृतं चेत् योगाभ्यासजात् संस्कारात् बलवत्तरम् अधर्मादिलक्षणं कर्म तदा योगाभ्यासजनितेन संस्कारेण ह्रियते। अधर्मश्चेत् बलवत्तरः कृतः तेन योगजः अपि संस्कारः अभिभूयत एव तत्क्षये तु योगजः संस्कारः स्वयमेव कार्यम् आरभते न दीर्घकालस्थस्य अपि विनाशः तस्य अस्ति इति अर्थः। अतः जिज्ञासुरपि योगस्य
स्वरूपं ज्ञातुम् इच्छन् अपि योगमार्गे प्रवृत्तः सन्न्यासी योगभ्रष्टः। सामर्थ्यात् सः अपि शब्दब्रह्म वेदोक्त कर्मानुष्ठानफलम् अतिवर्तते, अतिक्रामति, अपाकरिष्यति। किम् उत बुद्ध्वा यः योगं तन्निष्ठः अभ्यासं कुर्यात्। कुतश्च योगित्वं श्रेयः इति। प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्बिषः, अनेकजन्म संसिद्धः ततो याति परां गतिम्। प्रयत्नात् यतमानः अधिकं यतमान इत्यर्थः। तत्र योगी विद्वान् संशुद्धकिल्बिषः, विशुद्धकिल्बिषः, संशुद्धपापः, अनेकजन्म संसिद्धः, अनेकेषु जन्मसु किंचित् किंचित् संस्कारजातम् उपचित्य तेन उपचितेन अनेकजन्मकृतेन संसिद्धः, अनेकजन्म संसिद्धः ततः लब्ध सम्यक् दर्शनः सन् याति परां प्रकृष्टां गतिम्। यस्माद् एवं तस्मात् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः, कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन। तपस्विभ्यः अधिकः योगी, ज्ञानिभ्यः अपि ज्ञानम् अत्र शास्त्रार्थपाण्डित्यम्, तद्वद्भ्योऽपि मतः ज्ञातः अधिकः श्रेष्ठः इति। कर्मिभ्यः अग्निहोत्रादिकर्म, तद्वद्भ्यः अधिकः योगी विशिष्टः। यस्मात् तस्माद् योगी भव अर्जुन। योगिनाम् अपि सर्वेषां मद्गतेनान्तरात्मना, श्रद्धावान् भजते यो मां स मे युक्ततमो मतः। इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ध्यानयोगो नाम षष्ठोऽध्यायः। योगिनाम् अपि सर्वेषां रुद्रादित्यादि ध्यानपराणां मध्ये मद्गतेन मयि वासुदेवे समाहितेन अंतरात्मना अंतःकरणेन श्रद्धावान् श्रद्धानः सन् भजते सेवते यो मां स मे मम युक्ततमः अतिशयेन युक्तः मतः अभिप्रेतः इति। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्द भगवत् पूज्यपाद शिष्यस्य श्रीमच्छंकर भगवतः कृतौ श्रीमद्भगवद्गीता भाष्ये षष्ठोऽध्यायः।